पुत्र पौत्र प्रपुत्रं च देवे गणनायकः। ओं भक्ति पुष्प समर्पयामि। ओं यस्य लोम्नि स्थिता मेघा सिन्धु सागराणि मग्नं मुखे समुद्रा चत्वारं तस्मै भूयात्मने नमः। ओं भक्ति पुष्प समर्पयामि। ओं सूर्यस्य मंगारकज्जं दिव शुक्रातिराहव केतुरेतु प्रयसन्तो ममायु बलमृतमम्। ओं भक्ति पुष्प समर्पयामि। ओं इन्द्राग्निगमनयुतः वरुण देवधनाधिप शङ्कर पद्मयनितं पान्तु सर्वदा। भक्ति पुष्प समर्पयामि। ओं स्थानेश्वरी नमस्तुभ्यं रूपसुख्यसदायिनि स्थानकामपदे देवे सदा मङ्गलकारिणे। ओं यस्यार्थे क्रियते पूजा अस्माकं वरदो भवः। ओं वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणे नारायणे रुद्र अम्बिके भास्करे तथा भिन्नाभिन्नं कर्तव्यं पञ्चदेव नमस्ते। ओं वनस्पति रसदिव्यं गन्धाभ्यासमनोहराघ्राणं धूपदेवानां धूपं प्रतिदशा। ओं धूपदिवाख्यमालाभ्य सदा नमः वनस्पति। ओम सहस्रीशा सहस्रपाल सहभूमि सर्वसुरसंलग्न गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले सन्नसन्नादि भवः कुरुक्षेत्र वयं पुष्कराणि च एतानि पुण्यतीर्थानि महायामि अत्रागतः। ओम पादासं नमः। ओम मनीषाय स्थाने पादासं नमः। मनीषाय स्थाने पाद्यं नमः। ओम गणेशाय स्थाने पाद्यं नमः। गणेशाय स्थाने अर्घ्योदकं च गणेशाय स्थाने। ओम गन्ध नमः गन्ध ज्वरामुरस्वनित्यपुष्पपरिष्ठानि ईश्वरि सर्वभूतानां द्वारा शिरस्यते। ओम शिरस्यते लक्ष्मी सह। ओम विघ्नेश्वराय नमः। विघ्नेश्वराय महायामि। विघ्नेश्वराय अत्रागतः। ओम गणपत्यादि पंचदेवताभ्यो नमः। ओम गणनात्वा गणपति हवामये। ओम प्रियनात्वा प्रियपति हवामये। ओम निजनित्वा निजपति हवामये। वसो मम गणपतये नमः। ओम गणेशाय गन्धपुष्पं धूपदीपार्थे माल्यार्थे स्वधा नमः।